आशानामाशापालेभ्यश्चतुर्भ्यो अमृतेभ्यः इदं भूतस्याध्यक्षेभ्यो विधेमाहविषा वयम् य आशानामाशापालाश्चत्वारस्थना देवाः तेनो निर्वृत्याः पाशेभ्यो मुञ्चतां हासोऽंहसः अस्रामस्त्वाहविषायजाम्यश्लोणस्त्वाघृतेनाजुहोमि य आशानामाशापालस्तुरीयो देवः स नः सुभूतमेह वक्षत् स्वस्ति मात्र उत पित्रेणो अस्तु स्वस्ति गोभ्यो जगते पुरुषेभ्यः विश्वं सुभूतं सुविदत्रन्नो अस्तु ज्योगेव दृशेम सूर्यम् आशानामाशापालेभ्यश्चतुर्भ्यो अमृतेभ्यः इदं भूतस्याध्यक्षेभ्यो विधेमाहविषा वयम् य आशानामाशापालाश्चत्वारस्थना देवाः तेनो निर्वृत्याः पाशेभ्यो मुञ्चतां हासोऽंहसः अस्रामस्त्वाहविषायजाम्यश्लोणस्त्वाघृतेनाजुहोमि य आशानामाशापालस्तुरीयो देवः स नः सुभूतमेह वक्षत् स्वस्ति मात्र उत पित्रेणो अस्तु स्वस्ति गोभ्यो जगते पुरुषेभ्यः विश्वं सुभूतं सुविदत्रन्नो अस्तु ज्योगेव दृशेम सूर्यम् आशानामाशापालेभ्यश्चतुर्भ्यो अमृतेभ्यः इदं भूतस्याध्यक्षेभ्यो विधेमाहविषा वयम् य आशानामाशापालाश्चत्वारस्थना देवाः तेनो निर्वृत्याः पाशेभ्यो मुञ्चतां हासोऽंहसः अस्रामस्त्वाहविषायजाम्यश्लोणस्त्वाघृतेनाजुहोमि य आशानामाशापालस्तुरीयो देवः स नः सुभूतमेह वक्षत् स्वस्ति मात्र उत पित्रेणो अस्तु स्वस्ति गोभ्यो जगते पुरुषेभ्यः विश्वं सुभूतं सुविदत्रन्नो अस्तु ज्योगेव दृशेम सूर्यम् आशानामाशापालेभ्यश्चतुर्भ्यो अमृतेभ्यः इदं भूतस्याध्यक्षेभ्यो विधेमाहविषा वयम् य आशानामाशापालाश्चत्वारस्थना देवाः तेनो निर्वृत्याः पाशेभ्यो मुञ्चतां हासोऽंहसः अस्रामस्त्वाहविषायजाम्यश्लोणस्त्वाघृतेनाजुहोमि य आशानामाशापालस्तुरीयो देवः स नः सुभूतमेह वक्षत् स्वस्ति मात्र उत पित्रेणो अस्तु स्वस्ति गोभ्यो जगते पुरुषेभ्यः विश्वं सुभूतं सुविदत्रन्नो अस्तु ज्योगेव दृशेम सूर्यम् आशानामाशापालेभ्यश्चतुर्भ्यो अमृतेभ्यः इदं भूतस्याध्यक्षेभ्यो विधेमाहविषा वयम् य आशानामाशापालाश्चत्वारस्थना देवाः तेनो निर्वृत्याः पाशेभ्यो मुञ्चतां हासोऽंहसः अस्रामस्त्वाहविषायजाम्यश्लोणस्त्वाघृतेनाजुहोमि य आशानामाशापालस्तुरीयो देवः स नः सुभूतमेह वक्षत् स्वस्ति मात्र उत पित्रेणो अस्तु स्वस्ति गोभ्यो जगते पुरुषेभ्यः विश्वं सुभूतं सुविदत्रन्नो अस्तु ज्योगेव दृशेम सूर्यम् आशानामाशापालेभ्यश्चतुर्भ्यो अमृतेभ्यः इदं भूतस्याध्यक्षेभ्यो विधेमाहविषा वयम्
य आशानामाशापालाश्चत्वारस्थना देवाः तेनो निर्वृत्याः पाशेभ्यो मुञ्चतां हासोऽंहसः अस्रामस्त्वा हविषाय जाम्यश्लोणस्त्वा घृतेनाजुहोमि य आशानामाशापालस्तुरीयो देवः स नः सुभूतमेह वक्षत् स्वस्ति मात्र उत पित्रेणो अस्तु स्वस्ति गोभ्यो जगते पुरुषेभ्यः विश्वं सुभूतं सुवितत्रन्नो अस्तु ज्योगेव दृशेम सूर्यम्।